शोभनं भगिनी, यदा हि SS बिस्सा महोदयेन उक्तं यत् IKS इंडियन नॉलेज सिस्टम अस्ति तद् वस्तुतः संस्कृतमेव अस्ति। परम् इदानीम् अस्माकं शिक्षा प्रणाल्याम् EKS चलति, इंग्लिश नॉलेज सिस्टम चलति। एवं सिस्टम तेषाम् अस्ति। IKS इति एतस्मिन् विषये यूरोप् मध्ये सर्वे जानन्ति, अन्येपि जानन्ति भारतीय शिक्षा प्रणाली कीदृशी अस्ति। इदानीं सारस्वत अतिथि महोदयेन IKS इत्यस्य किञ्चित् लघु दिग्दर्शनं कारितम् आसीत्, तदेव अस्ति। परं सिस्टम अस्माकं IKIS भवेत्, इंडियन नॉलेज एंड इंडियन सिस्टम अपि यदि इंडियन भविष्यति अध्ययनस्य अध्यापनस्य तदावश्यकमस्ति। एतस्मिन् विषये किञ्चित् विशिष्ट अस्माकम् उद्बोधनार्थं भारतस्य प्रमुखः वैयाकरणाः प्रोफेसर श्रीधर मिश्र महोदयः अस्माभिः अवगतः। योऽन्तः प्रविश्यमवाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांशहस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। परम सम्माननीयाः अस्य कार्यक्रमस्य अध्यक्ष महोदयाः, किञ्च जयपुरप्रान्तस्य संस्कृतभारत्याः अध्यक्षाः मान्याः हरिशंकर भारद्वाज महोदयाः, किञ्च अत्र विशिष्टातिथित्वेन सम्प्राप्ताः प्राच्यपाश्चात्योभय विद्याविशारदाः, तत्र श्यामसुन्दर बिस्सा महोदयाः, किञ्च अत्र कार्यक्रमे इदानीं किं वक्तव्यं, वैदिक वाङ्मयस्य उताहो संस्कृत साहित्यस्य इतिहासभूताः मान्याः राजेन्द्र प्रसाद शर्मा महोदयाः, अस्य विश्वगुरुदीप आश्रमस्य महामण्डलेश्वर महोदयाः, कार्यक्रमस्य अस्य संयोजकाः, मंच संचालकाः, अन्य उपमञ्चं विराजमानाः संस्कृतानुरागिणः, संस्कृतसेवाव्रतिनः, शोधयः, प्रियंशच्छात्राश्च। महता प्रमोदस्य अयम् अवसरः अस्ति यद् अस्मिन् गुरुदीप आश्रमे संस्कृत भारत्या एष कार्यक्रमः अनुष्ठापितः। यद्यपि संस्कृत भारती संस्थायाः प्रादुर्भावः कदा बभूव इत्यस्य परिचयः कार्यक्रमस्य संयोजकेन श्रीमता रघुवीर शर्मणा व्याहृतमेव। अहमपि तद्दिनं स्मरामि। तदानीम् अहं देहल्याम् अध्ययने रतः आसम्। बलदेवानंद सागर महोदयाः ये संस्कृतस्य तत्र आकाशवाण्यां समाचार उद्घोषकाः आसन्, तेपि तत्र देहल्याम् आसम्। अहमपि अध्ययने रतः आसमिति त्रिभाषा सूच्यां संस्कृतस्य स्थानं कथं भवेत् एतदर्थं तत्र राजमार्गे देहल्यां किमपि आन्दोलनम् आयोजितम् आसीत्। संस्कृतं राजभाषा भवेत् एतदर्थं संस्कृतं व्यावहारिकं भवेत् इत्यावश्यकम् आसीत्। बोट् क्लब् मध्ये शताधिकाः सैनिकाः तत्र आसन्, सहस्राधिकाः जनाः तत्र आसन्। परञ्च यदि तत्र संस्कृतभाषायाः व्यवहारः न स्यात् तदा संस्कृतस्य व्यावहारिकत्वं कथम् अस्माभिः साधयितुं शक्यते इति प्रश्नः आसीत्। तेषु जनसम्मर्देषु यद्यपि अहं शास्त्रीकक्षायामेव अधीयान आसं, बोट् क्लब् मध्ये अहं संस्कृतभाषायामेव स्वकीयं भाषणं यदा प्रादाय तदा तत्र उपस्थिताः सर्वेपि नागरिकाः सैनिकाः संक्षुब्धाः जाताः यत् संस्कृतं कथं मृतभाषा उच्यते। इदानीम् एतादृशेन लघुना बालकेनैव अव्याहत गतिना संस्कृतं सम्भाष्यते, तथा उच्यते संस्कृतं मृतभाषा इति। इदानीम् अस्माभिः चर्चा भवति कथं संस्कृतं तत्र समाज मुख्य धारायाम् आगच्छेत्, तदर्थम् अस्माभिः किं करणीयमिति। तत्र यदि कश्चित् दोषः अस्ति, अस्माकीनाः एव ते दोषाः सन्ति। मैं तो यही कहूँगा कि यदि कोई दोष है तो हम सबका ही दोष है। संस्कृतम् अधीयानाः अपि संस्कृतम् अध्याप्यमानाः अपि वयं संस्कृतज्ञाः, संस्कृतं यदि न भाषमाणाः स्यां तदा छात्राः कथं प्रोत्साहः भविष्यन्ति। कक्षायां यदि अध्यापकाः संस्कृतभाषा माध्यमेन संस्कृतं विषयं नाध्यापयन्ति चेत् तथा
कथं छात्राः प्रोत्साहिताः भविष्यन्ति। अतः एतत् अस्माकं दायित्वं वर्तते यस्य विषयस्य वयम् अध्यापकाः तस्मिन् विषये तथा पाण्डित्यम् अस्मासु भवेत् येन छात्राः जानीयुः यत् संस्कृतभाषा तादृशी एव भाषा अस्ति यस्य व्यवहारः यथा मातृभाषायां भवति तथैव संस्कृतभाषायां भवितुमर्हति नात्र सन्देहः इति। वयम् अनेकानि शास्त्राणि ये अधीतवन्तः सन्तोपि यदि संस्कृतं न वदामः तदा संस्कृतस्य तत्र दोषः नास्ति, अस्माकम् अभ्यासस्य दोषः अस्ति। काचिदपि भाषा व्यवहारेण शिक्ष्यमाना भवति न केवलं ग्रन्थेषु दर्शनेन अवलोकनेन इति। इदानीम् एते ये विद्वांसः सन्ति एतेषां सर्वेषां नाम संस्कृतमयम् अस्ति। हरिशङ्कर संस्कृते अस्ति, रघुवीर संस्कृते अस्ति, श्याम सुंदर संस्कृते अस्ति। कः जनः अस्मासु तिष्ठति यस्य नाम संस्कृते नास्ति। सततं वयं संस्कृते व्यवहरामः परञ्च न जानीमः यद् व्यवहरामः तत् संस्कृतम् अस्ति। हम इस समय हमेशा संस्कृत बोल रहे होते हैं पर हमें ये मालूम नहीं होता है हम जो बोल रहे हैं वो संस्कृत है। जैसे अध्यापक सुयोग्य है एतद् वाक्यम् अस्ति, अस्मिन् वाक्ये अध्यापकः संस्कृत शब्द अस्ति, सुयोग्य संस्कृत शब्द अस्ति। जयपुरम रम्य है प्रदेश है, जयपुरम संस्कृत शब्द अस्ति, रम्य संस्कृत शब्द अस्ति, प्रदेश संस्कृत शब्द अस्ति। भवन्तः विचारयन्तु यत् कः एतादृशः शब्द अस्ति यः संस्कृतस्य शब्दः नास्ति, केवलं है हु इति क्रियामात्रम् अन्यस्य भाषायाः भवति, अन्यत् सर्वं संस्कृतस्य भवति। अतः एतादृशं यदि संस्कृतं प्रति अनुरागम् अस्माकं भविष्यति यत्किमपि अस्माभिः भाष्यते तत् संस्कृतमेव अस्ति नान्यत् काचित् अस्ति तदा छात्रेषु उत्साहः वर्धिष्यते इति। मन्यः इदानीं व्याकरणविषये एतैः आचार्यप्रवरैरुक्तं कस्मिन् विषये एतैर्न उक्तम् इति न वक्तुं शक्यते। ज्योतिषविषये अपि तथैव एतेषां पाण्डित्यम् अस्माभिः दृष्टं, व्याकरणेपि एतेषां पाण्डित्यं तथैव दृष्टं, दर्शनेपि एतेषां पाण्डित्यं तथैव दृष्टं। परञ्च इदानीम् आवश्यकता अस्ति एतस्य विषयस्य ज्ञानं छात्रेषु कथं गच्छेत्। अस्मासु अस्ति तत् तथा उपयोगितं नास्ति, एतद् ज्ञानम् अन्यस्मिन् कथं संगच्छेत् एतद् अस्माभिः योजनीयं। संस्कृत का बहुत भंडार हमारे ग्रंथ में है, ये मैंने नहीं रखता है बल्कि हम इन ज्ञान को अपने आने वाली संतति में कैसे बांट सके ये महत्वपूर्ण होता है। अतएव कालिदासेन उक्तम यत् उत्तम अध्यापकः स एव भवितुमर्हति यस्य पार्श्वे विषयस्य पर्याप्तं ज्ञानं भवेत् एवं तस्य प्राप्तस्य ज्ञानस्य संक्रमणस्य कला भवेत्। एतद् उभयं यस्य जनस्य पार्श्वे भवति स एव सम्यक् अध्यापकः भवितुमर्हति इति। इदानीम् अस्माकं वैज्ञानिकैः तृतीयचन्द्रयानं प्रेक्षितं, वैज्ञानिकैरुक्तं यदि अस्माभिः कृतं तस्य मूलं संस्कृत ग्रन्थः इति। यतोहि विष्णुपुराणे अस्माभिः दृष्टं पृथिवी का पृथिव्याः आयतं किं, पृथिव्याः चन्द्रलोकस्य आयतं किं, पृथिव्याः सूर्यलोकस्य आयतं किं, भूर्लोकः किं, भुवर्लोकः किं, सर्वम् अस्माकं शास्त्रेषु लिखितम् अस्ति, योजनं गणितम् अस्ति। अतः तद् गणितम् आयतं दृष्ट्वा अभ्यासं कृत्वा अस्माभिः वैज्ञानिकैः एतत् कार्यम् आसादितम् अस्ति। अतः यदि सर्वेषां मूलम् अस्ति तदा तत् संस्कृतम् अस्ति। इदानीम् आयुर्वेदविषये चर्चा क्रियते। पुराणग्रन्थेषु मानवजीवनस्य संरचना विषये यादृशं वैज्ञानिकम् अस्ति यथा स्त्री पुंसो संयोगः भवति तत्र शरीरे कीदृशः विकारः उत्पद्यते, सप्ताहे कीदृशः विकारः भवति, मासे कीदृशं परिवर्तनं जायते, मासत्रये कीदृशं परिवर्तनं जायते, एतत् चित्रमिव लिखितम् अस्ति। यदि ग्रन्थस्य अध्ययनं क्रियते साक्षात् चित्रमिव तत्र दृश्यते। कस्य रोगस्य निदानं कथं कर्तुं शक्यते तत् सर्वं तत्र चित्रमिव दृष्टं वर्तते। अस्माकं ग्रन्थे किं नास्ति, अस्माभिः न क्रियते। अस्माभिः संस्कृतज्ञैरपि चिन्त्यते किं कर्तव्यं कथं कर्तव्यं, समाजे अस्य उपयोगः अस्ति। इदानीम् एकः मन्त्रः आचार्यैरुक्तः, इदानीं संस्कृतसप्ताहस्य कार्यक्रमः अस्ति, तस्मिन् विषये अपि अस्माभिः किञ्चित् वक्तव्यम् आवश्यकम् अस्ति। भवन्तः जानन्ति एव यत् पूर्वकाले तत्र श्रावणपूर्णिमायां तिथौ उपकर्म आचरणं भवति स्म। अस्यां हि तिथौ
तत्र विद्यारम्भः आसीत्। गुरुकुले अधीयानः छात्रा विद्याया अभ्यासः प्रारम्भः वा तस्मादेव दिनात् कर्तुं प्रभवा भवन्ति स्म। अतः तद्दिनं यत् प्राचीनकाले विद्यारम्भस्य दिनम् आसीत् तद् आधारीकृत्य भारतीय सर्वकारेण तत्र संस्कृत दिवसत्वेन अथवा हो संस्कृत सप्ताहत्वेन अथवा संस्कृत मासत्वेन सर्वकारेण कारितम्। एतद् आलक्ष्य एतेषु दिनेषु संस्कृत विषयिणी चर्चा अस्माभिः कर्तव्या इति। पुराकाले यजमानस्य एवं च आचार्यस्य सम्बन्धविषये आसीत्। आचार्यः यजमानस्य हस्ते रक्षासूत्रं बध्नन्ति स्म पूर्वं काले। अतः तत्र पौराणिकः मन्त्रः अपि अस्माभिः श्रूयते। यदा बद्धन् दाक्षायणा हिरण्यगुं शतानीकाय सुमनस्य माना तन्म आबध्नामि शतसारदाय अस्मान् जरदष्टिर्यथा समिति। एष वैदिकः मन्त्रः अस्माभिः उच्चार्यते। परञ्च अस्य मन्त्रस्य कः अर्थः इति छात्रेषु यदि उद्बोध्यते चेत् तदा छात्रेषु जिज्ञासा भवति रक्षाबन्धनस्य किं प्रयोजनमिति। अहं संक्षिप्तेन वचामि। रक्षाबंधन का वो मंत्र है जो हमारे आचार्य अपने जजमान के हाथ में बांधते हैं। यदि उस मंत्र के अर्थ को हम अपने छात्रों या जजमानों या समाज को बताएंगे तो संस्कृत के प्रति उसकी निष्ठा और बढ़ जाएगी। मंत्र का अर्थ इस प्रकार है, मैं छात्रों के देश से हिंदी में बताना चाहूँगा, आगे फिर मैं संस्कृत में आ जाऊँगा। उस मंत्र का अभिप्राय है यदा बध्नन् दाक्षायणा शतानी हिरण्यम शतानीकाय सुमनस्य माना। शतानी को नाम राज्ञा जनकस्य कुले कश्चित् राजा जनक के कुल में शतानीक नाम के एक राजा हुआ करते थे, जिसको दक्ष कुल में उत्पन्न जो ब्राह्मण शुद्धांतःकरण जिसके अंतःकरण सूत्र थे, वे चूंकि राजा को बांधना था इसलिए हिरण्यमयम रक्षा सूत्रम बंधा, स्वर्ण निर्मित रक्षा सूत्र का बंधन किया। और वो कहते हैं जैसे दक्ष कुल में उत्पन्न ब्राह्मणों ने शतानीक राजा को रक्षा सूत्र से बंधन किया था, बांधा था, तन महाबद्धाम उसी रक्षा सूत्र को मैं बांधता हूँ। क्यों? उसका बांधने का क्या प्रयोजन है? तो लिखते हैं आयुष्मान, मैं आयुष्मान बन सकूं। जरदष्टि जराम अश्नुते व्याप्नोति जरदष्टि, प्राप्त वार्धक्य शरीर, मैं अपने शरीर को वृद्धावस्था तक प्राप्त करके जीवन बिताऊं। आयुष्याय, मैं आयुष्मान बन सकूं। इस उद्देश्य से यह रक्षा सूत्र बांधा जा रहा है। ये तो एतत्तु वेद काले आसीत्, पुराण काले भी आसीत्। तत् रक्षा मंत्र आसीत् येन बद्धो बली राजा दानवेन्द्रो महाबला तेन त्वां प्रति रक्षामि बध्नामि रक्षे माचल माचल। तत्र राजा बलि सदृशः कश्चित् दानी आसीत्, तेन वचनं कृतम् अथ यथा रक्षासूत्र बंधनेन बंधिता स्वस्मात् वचनात् न प्रस्थिता तथैव रक्षासूत्रस्य बंधनं कृत्वा कस्यचित् रक्षणात् बहिर्भूता न स्यामिति मदीयः अभिप्रायः आसीत्। अतः एतादृशी या अस्माकीना प्राक्तनी परंपरा वर्तते, सा परंपरा अस्माकं कल्याणाय वर्तते। इदानीम् आचार्येण एकः अन्योपि वैदिकः मन्त्रः उच्चारितः मन्ये। ओम आ ब्रह्मणो ब्रह्मवर्चसी जायताम्, आराष्ट्रे राजन्यशूरैखभ्योतिव्याधि जायताम्, दुग्धिर्धेनुर्बोधा निर्वाणा सुसप्ति पुरंदरजोषा जिष्णु रथेष्टा सभेयो युवास्य यजमानस्य वीरो जायताम्, निकामे निकामेन पर्जन्यो वर्षतु फलवत्यो न ओषधियः पच्यन्ताम् योगक्षेमो न कल्पतामिति। एष मन्त्रः अस्माभिः उच्चार्यते। परंच आशीर्वाद काले यदि अस्य मंत्रस्य अयम् अभिप्रायः इति उच्यते चेत् तदा सामाजिकाः जनाः आकृष्टाः भविष्यन्ति। अस्मिन् मंत्रे समस्तस्यापि जगतः कल्याणी भावना वर्तते। तत्र ब्राह्मणः ब्रह्मवर्चसी जायताम् इति कामना अस्ति। राजन्यः शूरः ईशभ्यः अतिव्याधि महारथो जायताम् इति क्षत्रियाणां कृते कल्याणी भावना अस्ति। एवमेव समाजे ये सामाजिकाः जनाः सन्ति तेषां सर्वेषां कल्याणं भवेत्। एतदर्थम् अस्माकं वैदिकः मन्त्रः प्राचीन काले याज्ञे कर्मणि माङ्गलिके कर्मणि च उच्चार्यन्ते स्म। इदानीमपि तत् अनुवर्तत एव। अतः
संस्कृतस्य प्रासंगिकता पूर्वस्मिन् कालेऽप्यासीत् इदानीम् अपि अस्ति। मध्ययुगं किमप्यागतं यत्र अस्माकीना पराधीनता आसीत्। पूर्वं तु मुगलैः पराजिता वयम्, अनन्तरम् आङ्ग्लैः पराजिता वयम्। अतः तेषाम् एषा संस्कृतिः आसीत् यत् संस्कृतं यदि भग्नं स्यात् तदा यद्या संस्कृतिरपि भग्ना स्यात्। यदि यहाँ के संस्कृत को हटा देंगे तो यहाँ की संस्कृत भी नष्ट हो जाएगी। एतादृशी काचित् कुभावना तासु आसीत्। अतः संस्कृतस्य तेन विनाशः कृतः। परञ्च यदा अस्माकं देशः स्वातन्त्र्यम् अगात् पारतन्त्रस्य या धारणा अस्मासु आसीत् ततः क्रमशः इदानीम् उत्थानं जातं। संस्कृत भारती संस्थया तादृशं दृढं व्रतं संगृहीतं यावत् संस्कृतं लोकभाषा न स्यात् तावत् संस्कृतस्य प्रचारं वयं कुर्मः इति संस्कृत भारत्याः सर्वेपि सदस्याः दृढव्रतिना सन्ति इति दृश्यते। तस्य एषः प्रभावः दृश्यते न केवलं राजस्थान प्रान्ते अपितु उत्तरप्रदेशे, बंगप्रदेशे, महाराष्ट्रे, तमिलनाडु, मुम्बै क्षेत्रे यत्र क्वापि संस्कृत भारत्याः कर्मचारिणः सन्ति, सेवाव्रतिनः सन्ति तत्र अहर्निशं संस्कृतस्य प्रचारः प्रसारः तैः क्रियते एव। इदानीं बिहारस्य राजभवने संस्कृतसप्ताहस्य कार्यक्रमः आसीत्। तत्र फेस्बुक मध्ये अस्माभिः दृष्टं, दूरभाषेन मया सम्पर्कः कृतः। तैरुक्तं संस्कृत भारत्याः यावन्तः सदस्याः सन्ति ता एव अत्र उपस्थिताः सन्ति, अन्ये विद्वांसः आमन्त्रिताः न सन्ति इति कृत्वा भवन्तः नाहूताः सन्ति इति। यद्यपि अहम् उक्तवान् अहमपि संस्कृत भारत्याः एव सदस्यः अस्मि, जयपुरे अस्मि, इदानीं बिहारप्रान्ते नास्मि इति अन्या कथा। परञ्च सदस्यस्तु अहमपि अस्मि। परञ्च तेषां धारणा आसीत् इदानीं बिहारप्रान्तस्य संस्कृत भारतीयाः ये सत्र सदस्याः सन्ति ते एव आहूताः सन्ति, अत्र भवन्तः नाहूताः सन्ति। अतः अस्माभिः दृढसङ्कल्पना कर्तव्या यावत् संस्कृतं जनभाषा न भविष्यति तावत् जनाः किमपि वदन्तु, निन्दन्तु नीतिनिपुणा यदि वास्तुवन्तु, लक्ष्मी समाविशतु गच्छतु वा यथेष्टम्, अद्यैव मरणमस्तु युगान्तरे वा, न्यायात् पथः प्रविचलन्ति पतन्ति न धीरा। यदा छात्रान् गृहीत्वा एते सर्वे मदीया एव छात्राः सन्ति, दृढं वच्मि, ये सभी मेरे ही छात्र हैं। यदा एतान् छात्रान् गृहीत्वा यात्रायां वयं गच्छामः संस्कृतभाषायामेव व्यवहरामः। यान मध्ये यावन्तः जनाः भवन्ति ते सर्वान् आगत्य अस्मान् आवृत्तं कुर्वन्ति, कुतः असमागताः भवन्तः इति। अतः ते जानन्ति संस्कृत भाषा व्यावहारिकी भाषा अस्ति। परञ्च वयमेव न यदि व्यवहरिष्यामः तदा कः जानीयात् यत् संस्कृतं भाषा व्यावहारिकी भाषा अस्ति। यदा संस्कृतस्य व्यवहारः क्रियते चेत् तदा सामाजिकानाम् अन्येषां जनानाम् अस्मासु श्रद्धा वर्धते। इदानीं सर्वेपि जनाः सन्ति संस्कृतस्य, परञ्च यदि ज्ञायते एषः जनः सुसंस्कृतः अस्ति चेत् श्रद्धा सुतराम् आगच्छति। अतः यथा संस्कृतस्य जनस्य कृते श्रद्धा भावना भवति तथैव संस्कृतस्य कृतेपि अस्माकीना श्रद्धा भावना भवेत्। रामादिवत् प्रवर्तितव्यं न रावणादिवत् इति अस्माकीना संस्कृतिः वर्तते। अतः यद् यत् सद् आचरणम् अस्ति तत् सर्वं सद् आचरणं संस्कृते वर्णितम् अस्ति। अतः ध्यानेन मनसा श्रद्धया यदि संस्कृत भाषायाः अध्ययनम् अध्यापनम् अस्माभिः क्रियते तदा तद्दिनं दूरं नास्ति यद् वयं संस्कृतज्ञाः तथैव पूज्याः भविष्यामः यथा प्राचीनकाले अस्माकं संस्कृतज्ञाः विश्वेपि पूजिताः आसन्। अतएव मनुना यत् पूर्वस्मिन् काले उक्तम् एतद्देशप्रसूतस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः, सा एषा स्थितिः इदानीम् आगता अस्ति। अस्माकं देशस्य मान्याः प्रधानमन्त्रिणः यत्र क्वापि गच्छन्ति सर्वे जनाः जानन्ति यत् संस्कृतस्य एते प्रधानमन्त्रिणः सन्ति, संस्कृतस्य समाजस्य सुसंस्कृतस्य राष्ट्रस्य एते प्रधानमन्त्रिणः सन्ति। अस्माकं तकनीकी विज्ञाने तथा यशः नास्ति यथा आत्मविद्या क्षेत्रे अस्ति। अतः आध्यात्मिकी विद्या या विद्या अस्ति, संस्कृतस्य या विद्या अस्माकी नास्ति, तत्र यदि अस्माभिः श्रद्धया श्रमः क्रियते तदा नूनं पुनः अस्माकं भारतदेशः तथैव भविष्यति यथा पूर्वम् आसीत्। भवन्तः सर्वे माम् आहूतवन्तः, एतदर्थं कृते भवन्तः सर्वेपि नमस्याः सन्ति। स्वकीयं वाचम् अत्रैव विसृजामि। धन्यवादः।